समाप्तव्यम् ननो भूनाशुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् श्रीसूक्तम् जपेत्सदाम् आचमनीयम् समर्पयामि आचम्यानन्तरम् परिमळपत्रपुष्पाणि समर्पयामि समाप्तव्यम् ननो भूनाशुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् श्रीसूक्तम् जपेत्सदाम् आचमनीयम् समर्पयामि आचम्यानन्तरम् परिमळपत्रपुष्पाणि समर्पयामि समाप्तव्यम् ननो भूनाशुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् श्रीसूक्तम् जपेत्सदाम् आचमनीयम् समर्पयामि आचम्यानन्तरम् परिमळपत्रपुष्पाणि समर्पयामि समाप्तव्यम् ननो भूनाशुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् श्रीसूक्तम् जपेत्सदाम् आचमनीयम् समर्पयामि आचम्यानन्तरम् परिमळपत्रपुष्पाणि समर्पयामि